यस्मिन् कस्मिंश्चिदपि वा प्रान्ते निवसन् सः देवभाषां जानाति स्म, यतः सैव सम्पर्कभाषा आसीत् सर्वस्यापि देशस्य। तादृशी स्थितिः, तादृशं वैशिष्ट्यं, तादृशं महत्त्वम् अस्याः संस्कृतभाषायाः आसीत्। अनन्तरं विधर्मीयाणां म्लेच्छानां परिपालने अस्याः भाषायाः तत्स्थानम् अपागमत्। ते ताम् अधः पातयित्वा तत्स्थानं स्वीयभाषायै प्रादापयन् अधुना वयं सर्वेपि तदेव सत्यं मन्यमानाः। संस्कृतभाषा तु केषाञ्चिदेव भाषा, तैः सर्वेपि न व्यवहर्तुं पारयन्ति इति भ्राम्यन्तः तां म्लेच्छभाषामेव बहुमानयन्तः भ्रमकूपे वर्तामहे। परन्तु संस्कृतभाषायाः अयं महिमा अस्माभिः न विस्मर्तव्यः। यतो हि सर्वेपि विद्वांसः, सर्वदेशीयापि विद्वांसः, तेषां मातृभाषा या वा का वा भवतु, परन्तु तेषां रचना सर्वा अपि अनयैव भाषया अकार्षुः। आन्ध्रदेशीयः पण्डितराय जगन्नाथो वा भवतु, अन्नंभट्टो वा भवतु, द्रविडदेशीयः अप्पयदीक्षितो वा भवतु, धर्मराजाध्वरि वा भवतु, महाराष्ट्रीयः भट्टोजीदीक्षितो वा भवतु, नागेशभट्टो वा भवतु, मैथिलः गङ्गेशोपाध्यायो वा भवतु, वाचस्पतिमिश्रो वा भवतु, काश्मीरीयः क्षेमेन्द्रो वा भवतु, अभिनवगुप्तो वा भवतु, सर्वेपि संस्कृतभाषयैव स्वग्रन्थान् प्राणयिषुः। कुतो हेतोः? यद्यनयैव भाषया वयं ग्रन्थान् रचयेम, तदैव अस्माकं रचनाः सर्वदेशगतान् लोकान् प्राप्स्यन्ति।